आर्तत्राणैस्तोत्रं गङ्गाधरैस्तोत्रं च क्षीराम्भोनिधिमन्थनोद्भवविशात् सन्दैह्यमानान् सुरान् ब्रह्मादीनवलोक्य यः करुणया हालाहलाख्यं विषम् निःशङ्कं निजलीलया कवलयन् लोकानररक्षादरात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। क्षीरं स्वादुनिपीह मातुलगृहे गत्वा स्वकीयं गृहं क्षीरालाभवशेन खिन्नमनसे घोरं तपः कुर्वते कारुण्यादुपमन्यवे निरवधिं क्षीराम्बुधिं दत्तवान् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। मृत्युं वक्षसि ताडयन्निजपदध्यानैकभक्तं मुनिं मार्कण्डेयमपालयत्करुणया लिङ्गाद्विनिगत्य यः नेत्राम्भोजसमर्पणेन हरये भीष्टं रथाङ्गं ददौ आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। ऊढं द्रोणजयाद्रथादिरथिकैः सैन्यं महत्कौरवं दृष्ट्वा कृष्णसहायवन्तमपि तं भीतं प्रपन्नार्तिः पार्थं रक्षितवानमोघविषयं दिव्यास्त्रमुद्घोषयन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। बालं शैवकुलोद्भवं परिहसत् स्वज्ञातिपक्षाकुलं खिद्यन्तं तव मूर्ध्नि पुष्पनिचयं दातुं समुद्यत्करम् दृष्ट्वा नम्यवरिञ्चिरम्यनगरे पूजां त्वदीयां भजन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। सन्त्रस्तेषु पुरासुरासुरभया दिन्द्रादिवृन्दारके स्वारूढो धरणीधरं श्रुतिहयं कृत्वा मुरारिं शरम् रक्षन् यः कृपया समस्तविबुधान् जित्वा पुरारिञ्छणात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। श्रौतस्मार्तपथे पराङ्गमुखमपि प्रोद्यन्महापातकं विश्वातीतमपात्यमेव गतिरित्यालापयन्तं सकृत् रक्षन् यः करुणापयोनिधिरिति प्राप्तप्रसिद्धिः पुरा
ह्यार्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। गाङ्गं वेगमवाप्यमान्यविबुधैः सोढुं पुरा याचितो दृष्ट्वा भक्तभगीरथेन विनतो रुद्रो जटामण्डले कारुण्यादवनीतले सुरनदी मा पूरयत् पावनीम् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। आर्तत्राणस्तोत्रं सम्पूर्णम्। अर्धनारीश्वरस्तोत्रम् चाम्पेयगौरार्धशरीरकायै कर्पूरगौरार्धशरीरकाय धम्मिल्लकायै च जटाधराय नमः शिवायै च नमः शिवाय। कस्तूरिका कुङ्कुमचर्चितायै चितारजः पुञ्जविवर्जिताय कृतस्मरायै विकृतस्मराय नमः शिवायै च नमः शिवाय। झणत्कणत्कङ्कणनूपुरायै पादाब्जराजत्फणिनूपुराय हेमाङ्गदायै भुजाङ्गदाय नमः शिवायै च नमः शिवाय। विशालनीलोत्पललोचनायै विकासिपङ्केरुहलोचनाय समेक्षणायै विसमेक्षणाय नमः शिवायै च नमः शिवाय। मन्दारमालाकलितालकायै कपालमालाङ्कितकन्धराय दिव्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय। अम्भोदरश्यामलकुन्तलायै तडेत्प्रभाताम्रजटाधराय निरीश्वरायै निखिलेश्वराय नमः शिवायै च नमः शिवाय। प्रपञ्चसृष्ट्युन्मुखलास्यकायै समस्तसंहारकताण्डवाय जगज्जनन्यै जगदेकपित्रे नमः शिवायै च नमः शिवाय। प्रदीप्तरत्नोज्ज्वलकुण्डलायै स्फुरन्महापन्नगभूषणाय शिवान्वितायै च शिवान्विताय नमः शिवायै च नमः शिवाय। एतत्पठेदष्टकमिष्टदं यो भक्त्या शमान्यो भुवि दीर्घजीवी प्राप्नोति सौभाग्यमनन्तकालम् भूयात् सदा तस्य समस्तसिद्धिः। क्षीराम्भोनिधिमन्थनोद्भवविशात् सन्दैह्यमानान् सुरान् ब्रह्मादीनवलोक्य यः करुणया हालाहलाख्यं विषम् निःशङ्कं निजलीलया कवलयन् लोकानररक्षादरात्
आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः क्षीरं स्वादुनिपीहमातुलगृहे गत्वा स्वकीयं गृहं क्षीरालाभवशेन खिन्नमनसे घोरं तपः कुर्वते कारुण्यादुपमन्यवे निरवधिं क्षीराम्बुधिं दत्तवान् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः मृत्युं वक्षसि ताडयन्निजपदध्यानैकभक्तं मुनिं मार्कण्डेयमपालयत्करुणया लिङ्गाद्विनिगत्य यः नेत्राम्भोजसमर्पणेन हरये भीष्टं रथाङ्गं ददौ आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः ऊढं द्रोणजयाद्रथादिरथिकैः सैन्यं महत्कौरवं दृष्ट्वा कृष्णसहायवन्तमपि तं भीतं प्रपन्नार्तिः पार्थं रक्षितवानमोघविषयं दिव्यास्त्रमुद्घोषयन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः बालं शैवकुलोद्भवं परिहसत् स्वज्ञातिपक्षाकुलं खेद्यन्तं तव मूर्ध्नि पुष्पनिचयं दातुं समुद्यत्करं दृष्ट्वा नम्यवरिञ्चिरम्यनगरे पूजां त्वदीयां भजन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः सन्त्रस्तेषु पुरासुरासुरभया दिन्द्रादिवृन्दारके स्वारूढो धरणीधरं श्रुतिहयं कृत्वा मुरारिं शरम् रक्षन् यः कृपया समस्तविबुधान् जित्वा पुरारिञ्छणात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः श्रौतस्मार्तपथे पराङ्गमुखमपि प्रोद्यन्महापातकं विश्वातीतमपात्यमेव गतिरित्यालापयन्तं सकृत् रक्षन् यः करुणापयोनिधिरिति प्राप्तप्रसिद्धिः पुरा ह्यार्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः गाङ्गं वेगमवाप्यमान्यविबुधैः सोढुं पुरा याचितो दृष्ट्वा भक्तभगीरथेन विनतो रुद्रो जटामण्डले कारुण्यादवनीतले सुरनदी
मा पूरयत् पावनीम् आर्तत्राणपरायणः स भगवान् गंगाधरो मे गतिः। आर्तत्राणस्तोत्रं सम्पूर्णम्। अर्धनारीश्वरस्तोत्रम् चाम्पेयगौरार्धशरीरकायै कर्पूरगौरार्धशरीरकाय धम्मिल्लकायै च जटाधराय नमः शिवायै च नमः शिवाय। कस्तूरिका कुङ्कुमचर्चितायै चितारजः पुञ्जविवर्जिताय कृतस्मरायै विकृतस्मराय नमः शिवायै च नमः शिवाय। झणत्कणत्कङ्कणनूपुरायै पादाब्जराजत्फणिनूपुराय हेमाङ्गदायै भुजाङ्गदाय नमः शिवायै च नमः शिवाय। विशालनीलोत्पललोचनायै विकासिपङ्केरुहलोचनाय समेक्षणायै विसमेक्षणाय नमः शिवायै च नमः शिवाय। मन्दारमालाकलितालकायै कपालमालाङ्कितकन्धराय दिव्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय। अम्भोदरश्यामलकुन्तलायै तडेत्प्रभाताम्रजटाधराय निरीश्वरायै निखिलेश्वराय नमः शिवायै च नमः शिवाय। प्रपञ्चसृष्ट्युन्मुखलास्यकायै समस्तसंहारकताण्डवाय जगज्जनन्यै जगदेकपित्रे नमः शिवायै च नमः शिवाय। प्रदीप्तरत्नोज्ज्वलकुण्डलायै स्फुरन्महापन्नगभूषणाय शिवान्वितायै च शिवान्विताय नमः शिवायै च नमः शिवाय। एतत्पठेदष्टकमिष्टदं यो भक्त्या समान्यो भुवि दीर्घजीवी प्राप्नोति सौभाग्यमनन्तकालं भूयात् सदा तस्य समस्तसिद्धिः। क्षीराम्भोनिधिमन्थनोद्भवविशात् सन्दैह्यमानान् सुरान् ब्रह्मादीनवलोक्य यः करुणया हालाहलाख्यं विषम् निःशङ्कं निजलीलया कवलयन् लोकानररक्षादरात् आर्तत्राणपरायणः स भगवान् गंगाधरो मे गतिः। क्षीरं स्वादुनिपीहमातुलगृहे गत्वा स्वकीयं गृहं क्षीरालाभवशेन खिन्नमनसे घोरं तपः कुर्वते कारुण्यादुपमन्यवे निरवधिं क्षीराम्बुधिं दत्तवान्
आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः मृत्युं वक्षसि ताडयन्निजपदध्यानैकभक्तं मुनिं मार्कण्डेयमपालयत्करुणया लिङ्गाद्विनिगत्य यः नेत्राम्भोजसमर्पणेन हरये भीष्टं रथाङ्गं ददौ आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः ऊढं द्रोणजयाद्रथादिरथिकैः सैन्यं महत्कौरवं दृष्ट्वा कृष्णसहायवन्तमपि तं भीतं प्रपन्नार्तिः पार्थं रक्षितवानमोघविषयं दिव्यास्त्रमुद्घोषयन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः बालं शैवकुलोद्भवं परिहसत् स्वज्ञातिपक्षाकुलं खेद्यन्तं तव मूर्ध्नि पुष्पनिचयं दातुं समुद्यत्करम् दृष्ट्वा नम्यवरिञ्चिरम्यनगरे पूजां त्वदीयां भजन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः सन्त्रस्तेषु पुरासुरासुरभया दिन्द्रादिवृन्दारके स्वारूढो धरणीधरं श्रुतिहयं कृत्वा मुरारिं शरम् रक्षन् यः कृपया समस्तविबुधान् जित्वा पुरारिञ्छणात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः श्रौतस्मार्तपथे पराङ्गमुखमपि प्रोद्यन्महापातकं विश्वातीतमपात्यमेव गतिरित्यालापयन्तं सकृत् रक्षन् यः करुणापयोनिधिरिति प्राप्तप्रसिद्धिः पुरा ह्यार्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः गाङ्गं वेगमवाप्यमान्यविबुधैः सोढुं पुरा याचितो दृष्ट्वा भक्तभगीरथेन विनतो रुद्रो जटामण्डले कारुण्यादवनीतले सुरनदी मा पूरयत् पावनीम् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः आर्तत्राणस्तोत्रं सम्पूर्णम् अर्धनारीश्वरस्तोत्रं चाम्पेयगौरार्धशरीरकायै कर्पूरगौरार्धशरीरकाय धम्मिल्लकायै च जटाधराय नमः शिवायै च नमः शिवाय
कस्तूरिका कुङ्कुमचर्चितायै चितारजः पुञ्जविवर्जिताय कृतस्मरायै विकृतस्मराय नमः शिवायै च नमः शिवाय झणत्कणत्कङ्कणनूपुरायै पादाब्जराजत्फणिनूपुराय हेमाङ्गदायै भुजाङ्गदाय नमः शिवायै च नमः शिवाय विशालनीलोत्पललोचनायै विकासिपङ्केरुहलोचनाय समेक्षणायै विसमेक्षणाय नमः शिवायै च नमः शिवाय मन्दारमालाकलितालकायै कपालमालाङ्कितकन्धराय दिव्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय अम्भोदरश्यामलकुन्तलायै तडेत्प्रभाताम्रजटाधराय निरीश्वरायै निखिलेश्वराय नमः शिवायै च नमः शिवाय प्रपञ्चसृष्ट्युन्मुखलास्यकायै समस्तसंहारकताण्डवाय जगज्जनन्यै जगदेकपित्रे नमः शिवायै च नमः शिवाय प्रदीप्तरत्नोज्ज्वलकुण्डलायै स्फुरन्महापन्नगभूषणाय शिवान्वितायै च शिवान्विताय नमः शिवायै च नमः शिवाय एतत्पठेदष्टकमिष्टदं यो भक्त्या शमान्यो भुवि दीर्घजीवी प्राप्नोति सौभाग्यमनन्तकालं भूयात् सदा तस्य समस्तसिद्धिः क्षीराम्भोनिधिमन्थनोद्भवविशात् सन्दैह्यमानान् सुरान् ब्रह्मादीनवलोक्य यः करुणया हालाहलाख्यं विषम् निःशङ्कं निजलीलया कवलयन् लोकानररक्षादरात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः क्षीरं स्वादुनिपीहमातुलगृहे गत्वा स्वकीयं गृहं क्षीरालाभवशेन खिन्नमनसे घोरं तपः कुर्वते कारुण्यादुपमन्यवे निरवधिं क्षीराम्बुधिं दत्तवान् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः मृत्युं वक्षसि ताडयन्निजपदध्यानैकभक्तं मुनिं मार्कण्डेयमपालयत्करुणया लिङ्गाद्विनिगत्य यः नेत्राम्भोजसमर्पणेन हरये भीष्टं रथाङ्गं ददौ
आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। ऊढं द्रोणजयाद्रथादिरथिकैः सैन्यं महत्कौरवं दृष्ट्वा कृष्णसहायवन्तमपि तं भीतं प्रपन्नार्तिः। पार्थं रक्षितवानमोघविषयं दिव्यास्त्रमुद्घोषयन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। बालं शैवकुलोद्भवं परिहसत् स्वज्ञातिपक्षाकुलं खेद्यन्तं तव मूर्ध्नि पुष्पनिचयं दातुं समुद्यत्करम्। दृष्ट्वा नम्यवरिञ्चिरम्यनगरे पूजां त्वदीयां भजन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। सन्त्रस्तेषु पुरासुरासुरभया दिन्द्रादिवृन्दारके स्वारूढो धरणीधरं श्रुतिहयं कृत्वा मुरारिं शरम्। रक्षन् यः कृपया समस्तविबुधान् जित्वा पुरारिञ्छणात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। श्रौतस्मार्तपथे पराङ्गमुखमपि प्रोद्यन्महापातकं विश्वातीतमपात्यमेव गतिरित्यालापयन्तं सकृत्। रक्षन् यः करुणापयोनिधिरिति प्राप्तप्रसिद्धिः पुरा ह्यार्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। गाङ्गं वेगमवाप्यमान्यविबुधैः सोढुं पुरा याचितो दृष्ट्वा भक्तभगीरथेन विनतो रुद्रो जटामण्डले। कारुण्यादवनीतले सुरनदी मा पूरयत् पावनीम् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। आर्तत्राणस्तोत्रं सम्पूर्णम्। अर्धनारीश्वरस्तोत्रं चाम्पेयगौरार्धशरीरकायै कर्पूरगौरार्धशरीरकाय धम्मिल्लकायै च जटाधराय नमः शिवायै च नमः शिवाय। कस्तूरिका कुङ्कुमचर्चितायै चितारजः पुञ्जविवर्जिताय कृतस्मरायै विकृतस्मराय नमः शिवायै च नमः शिवाय। झणत्कणत्कङ्कणनूपुरायै पादाब्जराजत्फणिनूपुराय हेमाङ्गदायै भुजाङ्गदाय नमः शिवायै च नमः शिवाय।
विशालनीलोत्पललोचनायै विकासिपङ्केरुहलोचनाय समेक्षणायै विसमेक्षणाय नमः शिवायै च नमः शिवाय। मन्दारमालाकलितालकायै कपालमालाङ्कितकन्धराय दिव्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय। अम्भोदरश्यामलकुन्तलायै तडेत्प्रभाताम्रजटाधराय निरीश्वरायै निखिलेश्वराय नमः शिवायै च नमः शिवाय। प्रपञ्चसृष्ट्युन्मुखलास्यकायै समस्तसंहारकताण्डवाय जगज्जनन्यै जगदेकपित्रे नमः शिवायै च नमः शिवाय। प्रदीप्तरत्नोज्ज्वलकुण्डलायै स्फुरन्महापन्नगभूषणाय शिवान्वितायै च शिवान्विताय नमः शिवायै च नमः शिवाय। एतत्पठेदष्टकमिष्टदं यो भक्त्या शमान्यो भुवि दीर्घजीवी प्राप्नोति सौभाग्यमनन्तकालं भूयात् सदा तस्य समस्तसिद्धिः। क्षीराम्भोनिधिमन्थनोद्भवविशात् सन्दैह्यमानान् सुरान् ब्रह्मादीनवलोक्य यः करुणया हालाहलाख्यं विषम् निःशङ्कं निजलीलया कवलयन् लोकानररक्षादरात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। क्षीरं स्वादुनिपीहमातुलगृहे गत्वा स्वकीयं गृहं क्षीरालाभवशेन खिन्नमनसे घोरं तपः कुर्वते कारुण्यादुपमन्यवे निरवधिं क्षीराम्बुधिं दत्तवान् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। मृत्युं वक्षसि ताडयन्निजपदध्यानैकभक्तं मुनिं मार्कण्डेयमपालयत्करुणया लिङ्गाद्विनिगत्य यः नेत्राम्भोजसमर्पणेन हरये भीष्टं रथाङ्गं ददौ आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः। ऊढं द्रोणजयाद्रथादिरथिकैः सैन्यं महत्कौरवं दृष्ट्वा कृष्णसहायवन्तमपि तं भीतं प्रपन्नार्तिः पार्थं रक्षितवानमोघविषयं दिव्यास्त्रमुद्घोषयन्
आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः बालं शैवकुलोद्भवं परिहसत् स्वज्ञातिपक्षाकुलं खेद्यन्तं तव मूर्ध्नि पुष्पनिचयं दातुं समुद्यत्करम् दृष्ट्वा नम्यवरिञ्चिरम्यनगरे पूजां त्वदीयां भजन् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः सन्त्रस्तेषु पुरासुरासुरभया दिन्द्रादिवृन्दारके स्वारूढो धरणीधरं श्रुतिहयं कृत्वा मुरारिं शरम् रक्षन् यः कृपया समस्तविबुधान् जित्वा पुरारिञ्छणात् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः श्रौतस्मार्तपथे पराङ्गमुखमपि प्रोद्यन्महापातकं विश्वातीतमपत्यमेव गतिरेत्यालापयन्तं सकृत् रक्षन् यः करुणापयोनिधिरिति प्राप्तप्रसिद्धिः पुरा ह्यार्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः गाङ्गं वेगमवाप्यमान्यविबुधैः सोढुं पुरा याचितो दृष्ट्वा भक्तभगीरथेन विनतो रुद्रो जटामण्डले कारुण्यादवनीतले सुरनदी मा पूरयत् पावनीम् आर्तत्राणपरायणः स भगवान् गङ्गाधरो मे गतिः आर्तत्राणस्तोत्रं सम्पूर्णम् अर्धनारीश्वरस्तोत्रं चाम्पेयगौरार्धशरीरकायै कर्पूरगौरार्धशरीरकाय धम्मिल्लकायै च जटाधराय नमः शिवायै च नमः शिवाय कस्तूरिकाकुङ्कुमचर्चितायै चितारजः पुञ्जविवर्जिताय कृतस्मरायै विकृतस्मराय नमः शिवायै च नमः शिवाय झणत्कणत्कङ्कणनूपुरायै पादाब्जराजत्फणिनूपुराय हेमाङ्गदायै भुजाङ्गदाय नमः शिवायै च नमः शिवाय विशालनीलोत्पललोचनायै विकासिपङ्केरुहलोचनाय समेक्षणायै विसमेक्षणाय नमः शिवायै च नमः शिवाय मन्दारमालाकलितालकायै कपालमालाङ्कितकन्धराय दिव्याम्बरायै च दिगम्बराय
नमः शिवायै च नमः शिवाय। अम्भोदरश्यामलकुन्तलायै तडेत्प्रभाताम्रजटाधराय निरीश्वरायै निखिलेश्वराय नमः शिवायै च नमः शिवाय। प्रपञ्चसृष्ट्युन्मुखलास्यकायै समस्तसंहारकताण्डवाय जगज्जनन्यै जगदेकपित्रे नमः शिवायै च नमः शिवाय। प्रदीप्तरत्नोज्ज्वलकुण्डलायै स्फुरन्महापन्नगभूषणाय शिवान्वितायै च शिवान्विताय नमः शिवायै च नमः शिवाय। एतत्पठेदष्टकमिष्टदं यो भक्त्या शमान्यो भुवि दीर्घजीवी प्राप्नोति सौभाग्यमनन्तकालं भूयात् सदा तस्य समस्तसिद्धिः भूयात् सदा तस्य समस्तसिद्धिः। श्रीमत्परमहंस परिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ अर्धनारीश्वरस्तोत्रं सम्पूर्णम्।